अहमिदानीं व्याकरणं पठन् अस्मि। अतः अहं चिन्तितवान् चलचित्राणि यूट्यूब् मध्ये करोमि चेत् मम पुनस्मरणार्थं मम स्वाध्यायार्थमपि सम्यक् भवति, अन्येषामपि सहायार्थं भवेत्। अतः द्वाभ्यां शिलाखण्डाभ्याम् एकः आम्रः एव एतत्। यदा भवन्तः सर्वे दोषान् पश्यन्ति, कृपया मां वदतु, मम जिज्ञासा अस्ति तान् दोषान् ज्ञातुम्। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अस्तु, अद्य वयम् अष्टाध्याय्यां संज्ञाप्रकरणम् इति पश्यामः। संज्ञाप्रकरणे इत्संज्ञा इति प्रथमम् अस्ति। वैयाकरणानाम् एका विशिष्टा संज्ञा। इत्संज्ञाप्रकरणे प्रथमं सूत्रमस्ति उपदेशे जनुनासिक इति। प्रथमोऽध्यायः तृतीयः पादः द्वितीयं सूत्रम्। अस्य सूत्रस्य अर्थः कः? उपदेशः इत्युक्ते आद्योच्चारणम्। आद्योच्चारणम् इति यद् मुनित्रयाणां प्रथमम् उच्चारणमस्ति तदेव उपदेशः। मुनित्रयः इत्युक्ते वररुचिं, पतञ्जलि, पाणिनिः। एकः भाष्यकारः, एकः सूत्रकारः, एकः वाक्यकारः इति मुनित्रयाणां प्रथमम् उच्चारणमस्ति, तदेव उपदेशः। अनन्तरम् अनुनासिकः, मुखनासिका वचनोनुनासिकः इति पाणिनेः सूत्रम् अस्ति। इत्युक्ते मुखनासिकाभ्यां यत् उच्चारणं भवति तदेव तत् अनुनासिकः इति उच्यते। अनन्तरम् अच् इति स्वरः, अ इ उन् ऋ ए ओ ऐ औच्, अच् इति स्वराणां प्रत्याहारः। सूत्रार्थः अस्ति उपदेशे अनुनासिकस्य अच् वर्णस्य इत्संज्ञा भवति, इत्संज्ञा प्राप्तिः भवति तस्य। उदाहरणार्थं पठ इति धातोः अन्तिमः अकारः अनुनासिकाकारः अस्ति, अतः तस्य इत्संज्ञा भवति। एध इति धातोः अन्तिम अकारस्यापि अनुनासिकः एव, अतः तस्यापि इत्संज्ञा भवति इत्येव तस्य एप्लिकेशन् अस्ति। वदति अग्रिमं सूत्रमस्ति हलन्त्यम्। हलन्त्यम् सूत्रार्थः हल् इत्युक्ते व्यञ्जनम्, अच्वत् तदपि एकः प्रत्याहारः, व्यञ्जनानां प्रत्याहारः हल्। हयवरट् लङ्यमगणनम् इति गच्छति, तदेव हल् प्रत्याहारः। अन्त्यम् इत्युक्ते अन्ते यद् विद्यमानः अस्ति तदन्त्यम्। अनन्तरं पूर्वस्मिन् सूत्रतः अनुवृत्तिः इति आगच्छति। सूत्रस्य लक्षणमस्ति यावत् किञ्चित् वयं वक्तुं शक्नुमः तावत् सम्यक् भवति। अतः पाणिनिः किं कृतवान् अत्र अष्टाध्याय्यां कानिचन पदानि पूर्वस्मात् सूत्रात् अनुवर्तयन्ति। अतः अस्मिन् श्लोके अनुवृत्तिः अस्ति। अतः सूत्रार्थः अस्ति अस्य उपदेशे अन्ते विद्यमानः हल् वर्णः इत्संज्ञा भवति। उदाहरणार्थम् अच् इत्येव स्वीकुर्मः। अच् इति एकः प्रत्याहारः, उपदेशः अपि। अच् इति प्रत्याहारे चकारः अन्ते विद्यमानः हल् वर्णः किल, अतः तस्य इत्संज्ञा भवति। पुनः हल् अपि स्वीकरोतु। लकारः इति अन्त्यं व्यञ्जनम् अस्ति, अतः तस्य लकारस्य इत्संज्ञा प्राप्तिः भवति इति हलन्त्यम्। अनन्तरम् अस्ति न विभक्तौ तुस्माः इति सूत्रम्। इत्युक्ते न विभक्तौ, विभक्तौ इत्युक्ते विभक्तिप्रत्ययेषु। विभक्तिप्रत्ययः इत्युक्ते रामः, रामो, रामः इति अस्ति किल, वयं सर्वे जानीमः। राम इति प्रातिपदिकमस्ति, तस्य अन्ते वयम् एकं प्रत्ययं योजयित्वा रामः इति शब्दरूपम् आगच्छति। अतः तस्य प्रत्ययस्य नाम विभक्तिप्रत्ययः, सुप् इत्यादि तदनन्तरम् आगच्छति। सो अत्र तु विभक्तौ इत्युक्ते विभक्तिप्रत्ययेषु तुस्माः
इत्युक्ते तवर्गः। अष्टाध्याय्यां कु इति कवर्गः, चु इति चवर्गः, टु इति टवर्गः, पु इति पवर्गः इत्यादि। अतः तु इत्युक्ते अत्र तवर्गः। अनन्तरं तुस्माः, स इति अत्र सकारः इत्यर्थः, म अपि मकारः। अत्रापि अनुवृत्तिः अस्ति पूर्वस्मात् सूत्रात्, उपदेशे इत् हलन्त्यं च शब्दानाम् अनुवृत्तिः। सूत्रार्थः भवति यदा विभक्तिप्रत्ययेषु अन्ते तवर्गः वा सकारः वा मकारः वा अस्ति तदा तेषाम् इत्संज्ञा न भवति। स्मरन्तु, एतत् सूत्रं विभक्तिप्रत्ययानां विषये एव। अतः विभक्तिप्रत्ययेषु एव यदा तवर्गः सकारः मकारः वा अन्ते भवन्ति तेषाम् इत्संज्ञा न भवति। उदाहरणार्थम् अम् आम् इति द्वयोः मकारः अन्ते अस्ति, तस्य इत्संज्ञा न भवति। जस् शस् अपि तदेव, सकारस्य इत्संज्ञा न भवति इति अस्य सूत्रस्य अर्थः। अनन्तरमस्ति आदिर्निटुडवः। आदिः नाम आदौ, निटुडवः निटुडवः। नि इत्युक्ते नि इति शब्दः, टु इत्युक्ते अत्र टवर्गः न, टु इत्येव शब्दः, डु अपि शब्दः एव। सो नि टु डु अत्र शब्दाः एव। अनुवृत्तिः अपि अस्ति अत्र, उपदेशे इत् इति द्वयोः शब्दयोः। अतः सूत्रस्य अर्थः, उपदेशे यदा आदौ नि टु डु इति शब्दाः भवन्ति तेषाम् इत्संज्ञा भवति। उदाहरणार्थं निधृषा, नि इति आदौ अस्ति किल, अतः तस्य इत्संज्ञा भवति। टु ओष्वि इति उपदेशे टु आदौ अस्ति, अतः तस्य इत्संज्ञा। डुग्रिञ्ज् इति उपदेशे आदौ डु इति शब्दस्य इत्संज्ञा। अनन्तरं शफ् प्रत्ययस्य, शः इत्युक्ते अत्र षकारः तावदेव। प्रत्ययस्य इत्युक्ते प्रत्ययः इति शब्दस्य षष्ठीविभक्तिः, अफिक्स् इति वक्तुं शक्नुमः। अनन्तरम् अनुवृत्तिः अस्ति, उपदेशे इत् आदिः च। अतः सूत्रार्थः अस्ति, यदा प्रत्ययस्य आदौ षकारः भवति तदा तस्य षकारस्य इत्संज्ञा प्राप्तिः भवति। उदाहरणार्थं श्वुन् श्यङ् इति। श्वुन् इति उपदेशे षकारः आदौ अस्ति, अतः षकारस्य इत्संज्ञा। श्यङ् अपि तदेव, षकारस्य इत्संज्ञा इति वयं वदामः। अनन्तरमस्ति सूत्रं चुटु इति। चुटु, चु इत्यस्य अर्थः अस्ति अत्र चवर्गः, टु इत्युक्ते अपि टवर्गः। अनुवृत्तिः अस्ति अस्मिन् श्लोके, अनुवृत्तिः अस्ति अस्मिन् सूत्रे, उपदेशे इत् आदिः प्रत्ययस्य च इति। अतः सूत्रार्थः अस्ति, यदा प्रत्ययस्य आदौ चवर्गव्यञ्जनं वा टवर्गव्यञ्जनं वा अस्ति तदा तस्य व्यञ्जनस्य इत्संज्ञा भवति। अनन्तरमस्ति लशक्वतद्धिते। लशकु अतद्धिते इति पदविभागः भवति। ल इत्युक्ते लकारः, श इत्युक्ते षकारः, कु इत्युक्ते कवर्गः, अतद्धिते इत्युक्ते न तद्धितप्रत्ययेषु नो चेत् तद्धितप्रत्ययान् विहाय इत्यर्थः। अनुवृत्तिः तु चुटु इति सूत्रवदेव, उपदेशे आदिः प्रत्ययस्य इत्। अतः अर्थः अस्ति, यदा प्रत्ययस्य आदौ लकारः षकारः कवर्गीयाः वा सन्ति तदा तेषाम् इत्संज्ञा भवति, किन्तु तद्धितप्रत्ययेषु मात्रमेतावत् न भवति। सो तद्धितप्रत्ययान् विहाय यदा प्रत्ययस्य आदौ लकार षकार कवर्गीयाः सन्ति तदा तेषाम् इत्संज्ञा भवति। उदाहरणार्थं ल्युट् इति अस्ति, तस्मिन् प्रत्यये लकारः आदौ अस्ति, अतः तस्य इत्।
श्यङ् इति प्रत्यये षकारः आदौ अस्ति, अतः तस्य इत्संज्ञा भवति। किन्तु स्मरणीयमेतत् तद्धितप्रत्ययेषु एतावत् इत्संज्ञा न आगच्छति। अनन्तरमस्ति तस्य लोपः। तस्य लोपः एतत् सूत्रं संज्ञाप्रकरणस्य अन्तिमं सूत्रमस्ति। तस्य इत्युक्ते इत्संज्ञकस्य इत् वर्णस्य, लोपः इत्युक्ते अदर्शनं। पाणिनेः सूत्रमस्ति अदर्शनं लोपः इति सः वदति। अदर्शनम् इति लोपः। सो एतत् सूत्रं किं वदति? इत्संज्ञकस्य इत्वर्णस्य लोपः भवति। एतदेव इत्संज्ञा प्रकरणम्।